क्रुद्धेशमर्दितमखः क्रुद्धेशमर्दितमखः सदुकृतशीर्षो सदुकृतशीर्षो देवप्रसादित देवप्रसादित हरादथ लब्धजीवः हरादथ लब्धजीवः त्वत्पूरितक्रतुवरः त्वत्पूरितक्रतुवरः पुनरापशान्तिं पुनरापशान्तिं सत्वं प्रशान्तिकर सत्वं प्रशान्तिकर पाहि मरुत्पुरेश पाहि मरुत्पुरेश. Now again let us repeat. क्रुद्धेशमर्दितमखः क्रुद्धेशमर्दितमखः सदुकृतशीर्षो सदुकृतशीर्षो देवप्रसादित देवप्रसादित हरादथ लब्धजीवः हरादथ लब्धजीवः त्वत्पूरितक्रतुवरः त्वत्पूरितक्रतुवरः पुनरापशान्तिं पुनरापशान्तिं सत्वं प्रशान्तिकर सत्वं प्रशान्तिकर पाहि मरुत्पुरेश पाहि मरुत्पुरेश. Now let us sing line by line slowly. क्रुद्धेशमर्दितमखः सदुकृतशीर्षो क्रुद्धेशमर्दितमखः सदुकृतशीर्षो देवप्रसादित हरादथ लब्धजीवः देवप्रसादित हरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश सत्वं प्रशान्तिकर पाहि मरुत्पुरेश. Now again let us repeat line by line slowly. क्रुद्धेशमर्दितमखः सदुकृतशीर्षो क्रुद्धेशमर्दितमखः सदुकृतशीर्षो देवप्रसादित हरादथ लब्धजीवः देवप्रसादित हरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश सत्वं प्रशान्तिकर पाहि मरुत्पुरेश. Now let us sing the full sloka slowly. क्रुद्धेशमर्दितमखः
हरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश. Now again let us sing the full sloka slowly. क्रुद्धेशमर्दितमखः सदुकृतशीर्षो देवप्रसादित हरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? क्रुद्धेशमर्दितमखः सदुकृतशीर्षो देवप्रसादितहरादतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द. गुरुवायूरप्पा चरणम्.